दशकं 63 ददृशिरे किल तत्क्षणमक्षत स्तनितजृम्भितकम्पितदिक्तटाः सुषमया भवदङ्गतुलां गताः व्रजपदोपरिवारिधरास्त्वया विपुलकरकमिश्रैः तोयदारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजितशृण्वन् मा भीभितेत्यभाणीः कुलह्य खलु गोत्रो दैवतं गोत्रशत्रोः विहतिमिह सरुन्ध्यात् को नु व संशयोऽस्मिन् इति सहसितवादी देवगोवर्धनाद्रिं त्वरितमुदममूलो मूलतो बालदोर्भ्यां तदनुगिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतले मृदुदेशे दूरतो वार्यतापे परिकरपरिमिश्रान् धेनुगोपानधस्तात् उपनिददत् अदत्ताः हस्तपद्मेन शैलं भवति विधृतशैले बालिकाभिर्वयस्यैः अपि विहितविलासं केलिलापादिलोले सविधमिलितधेनुः एकहस्तेन कण्डु यति सति पशुपालाः तोषमैषन्त सर्वे अतिमहान् गिरिरेष तु वामके करसरोरुहितं धरते चिरं किमिदमद्भुतमद्रिबलन्विति त्वदवलोके विराखति गोपकैः अहहदार्ष्ट्यममुष्यवटोर्गिरिं व्यतितबाहुरसौ अवरोपयेत् इति हरिस्त्वयि बद्धविगर्हणो दिवससप्तकमुग्रमवर्षयत् अचलति त्वयि देवपदात्पदं गलितसर्वजले च घनोत्करे अपहृते मरुतां पतिः त्वदभिशङ्कितधी समुपाद्रवत् सममुपेयुषि वर्षभरे तदा पशुपदेऽनुकुले च विनिर्गते भुवि विभो समुपाहितभूतरः प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि क्षितिधरो धरणे तव कश्रमः इति नुतस्त्रिदशैकमलापते गुरुपुरालय पालय मां गदात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।